ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य संज्ञाप्रकरणम् इति प्रकरणे वयं स्मः। तत्र विंशः पाठः गतः पाठः प्रवृत्तः। तस्मिन् गतपाठे अस्माभिः उच्चारणस्थानविचारमादाय उच्चारणस्थानसाम्यम् आदाय उदग्रन्थस्थः कश्चन विचारः कृतः। तत्र इतोपि पूर्वमेव अस्माकं विचारः प्रचलति स्म यत् तुल्यास्य सूत्रे यत्किञ्चित् स्थानसाम्यं विवक्षितम् अथवा यावत् स्थानसाम्यम् अपेक्षितम् इति। तत्र द्वितीयः यः पक्षः यावत् स्थानसाम्यम् एव तत्र विवक्षितं वर्तते तं पक्षमादाय एव अस्माभिः तत्र सिद्धान्तचर्चा कृता। तत्र च उद्ग्रन्थस्थः कश्चन विचारः उपस्थापितः। तदेव तस्य विचारस्य अन्ते किं कथितवान्, तस्मात् व्याख्याता किं कथितवान् तत् पश्यन्तु। तस्मात् आस्य भवयावत् स्थानसाम्यं सावर्ण्यप्रयोजकमिति शब्देन्दुशेखरे विस्तरः। शब्देन्दुशेखरः इति कश्चन ग्रन्थः वैयाकरणसिद्धान्तकौमुदी इति ग्रन्थस्य व्याख्यानभूतः ग्रन्थः। अतः सः ग्रन्थः तस्मिन् ग्रन्थे अयं विचारः चर्चितः वर्तते। नाम भाष्यादीनामेव तत्र सिद्धान्ताः वर्तन्ते, परन्तु प्रौढः सः ग्रन्थः भवति। अतः प्रौढग्रन्थस्य कश्चन प्रौढविषयः अत्र चर्चितः, यस्य च अवगमनाय सरलतया अस्माभिः कश्चन प्रयत्नः अत्र विहितः। एवं तर्हि तत्र नाम उच्चारणस्थानसाम्यात् कथं सावर्ण्यनिर्णयं कर्तव्यं, सवर्णसंज्ञायाः निर्णयं कस्याम् अवस्थायां कर्तव्यम् इति विचारः कश्चन गतपाठे सम्पन्नः। ततः परं सवर्णसंज्ञायै तत्र तुल्यास्य प्रयत्नं सवर्णम् इत्यत्र प्रयत्नाः अपि तत्र प्रयत्नानामपि तत्र सावर्ण्यं भवेत् इत्युक्तं। ताल्वादिस्थानम् आभ्यन्तरप्रयत्नश्च इति एतद्द्वयं यस्य येन तुल्यं तन्मितः सवर्णसंज्ञं स्यात् इति उक्तं। तर्हि तत्र प्रयत्नचर्चा अपि आरब्धा वर्तते गतपाठे। प्रयत्नाः चतुर्धा तत्र द्विधा वस्तुतः भवन्ति, आभ्यन्तरप्रयत्नाः बाह्यप्रयत्नाः। तत्रापि प्रथमः भेदः यः वर्तते आभ्यन्तरप्रयत्नः इति, तस्य चातुर्विध्यं भवति। ईषत् स्पृष्टेषत् स्पृष्टविवृतसंवृतभेदात् एवम्। अतः चातुर्विध्ये सति तत्र केषां केषां वर्णानां कः कः आभ्यन्तरप्रयत्नः भवति इत्यपि अस्माभिः दृष्टं। स्पृष्टं स्पर्शानां भवति, ईषत् स्पृष्टम् अन्तस्थानां भवति, विवृतम् ऊष्मणां स्वराणां च भवति। ह्रस्वस्य अवर्णस्य प्रयोगे तावत् संवृतत्वमेव भवति इत्युक्तम्। एवं किल। अतः एतावन्तः तत्र विचाराः प्रवृत्ताः। ततः तत्र तस्मिन्नेव आभ्यन्तरप्रयत्नानां विचारे एव वयं स्मः। तत्र कश्चन पूर्वपक्षः उत्थापितः आसीत् व्याख्याता। गतपाठे अन्तिमा पङ्क्तिः व्याख्यायाः अस्माभिः एवं पठिता आसीत्। नन्वेवं दण्ड आढकम् इत्यत्र अकारस्य आकारस्य च विवृतसंवृतप्रयत्नभेदेन सावर्ण्याभावात् सवर्णदीर्घो न स्यात् इत्यत आह। नाम अत्र सवर्णदीर्घः न भवेत् इति तस्य तादृशसमस्यायाम् उत्पन्नायां तत्र समाधानम् उच्यते। नाम प्रयोग इति मूले उक्तं, किमुक्तं, ह्रस्वस्य अवर्णस्य प्रयोगे संवृतम् इति। नाम एतावान् विषयः अस्माभिः गतपाठे पठितः, तस्य अत्र पुनः स्मरणं कृतम्। इदानीम् एकविंशः पाठः आरब्धः भवति संज्ञाप्रकरणस्य। एकविंशे अस्मिन् पाठे तावत् तत्र अग्रे विचारः क्रियते। प्राक्तनपाठे यः पक्षः उत्थापितः सः पक्षः अस्माकं बुद्धौ अस्ति एव। अतः वयम् इतः परम् अग्रिमं विचारम् अत्र पश्यन्तः स्मः। प्रयोग इति किमुक्तं मूले, ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं भवति। नाम यदा अस्माभिः प्रयोगः क्रियते अस्य अवर्णस्य तदा
एवं खलु तदा एषः संवृतः एव भवति इत्यर्थः। संवृतः नाम तत्र एतेषामपि केचन अर्थविशेषाः भवन्ति आभ्यन्तरप्रयत्नानां। पश्यन्तु तत्र प्रथमः आभ्यन्तरप्रयत्नः उक्तः आसीत् खलु स्पृष्टः, नाम यत्र येषां वर्णानाम् उच्चारणे ईषदिव तत्र स्पर्शः आधिक्येन जायमानः भवति येषां वर्णानाम् उच्चारणे ताल्वादिस्थानानां तेषां तत्र स्पर्शत्वं भवति अथवा स्पृष्टम् इति आभ्यन्तरप्रयतनं भवति इत्यर्थः। एवम् ईषत् स्पृष्टं नाम यत्र ईषदेव स्पर्शः जायमानः भवति येषां वर्णानाम् उच्चारणे ते वर्णाः ईषत् स्पृष्टवर्णाः। विवृतं यत्र मुखस्य तत्र विवृतिः जायते, विस्तारः जायते, ते येषां वर्णानाम् उच्चारणे ते वर्णाः विवृतभूताः भवन्ति। संवृतम् अग्रिमं संवृतं यत्र संवृतं नाम तत्र विवृतस्य विपरीतम् अथवा सङ्कोचम् इव वर्ण कण्ठादि उच्चारणस्थानानां तथा अत्यधिकः विस्तारः न जायते, तादृशं संवृतत्वं तत्र किञ्चित् अस्माभिः अर्थदृष्ट्या अपि अवगन्तुं शक्यते। भवतु प्रकृतमनुसरामः। एवं तर्हि किं कथितवान् नाम सवर्णदीर्घो न स्यात्। क्व न स्यात्? दण्ड आढकम् इत्यत्र न स्यात्। कुतः न स्यात्? यतः एकः श्रूयते दण्ड इत्यत्र डकारोत्तरवर्ती अकारः ह्रस्वः, आढकम् इत्यत्र तु दीर्घः। ह्रस्वस्य च उपरि मूले एव उक्तं किमुक्तं यत् अस्य तत्र संवृतं ह्रस्वस्य अवर्णस्य संवृतभेदः भवति, नाम संवृतम् इति आभ्यन्तरप्रयतनं भवति इति कथयति अग्रे। शास्त्रीयप्रक्रियाभिः परिनिष्ठितानां रामः कृष्णः इत्यादिशब्दानां प्रयोगे क्रियमाणः एव प्रयोगे क्रियमाणे एव तत्र शाकल्यलोपः वर्तते, क्रियमाणे एव प्रयोगे क्रियमाणे एव ह्रस्वस्य अवर्णस्य संवृतत्वम् इत्यर्थः। एवं किल नाम ह्रस्वस्य अवर्णस्य संवृतत्वं कदा? यदा शास्त्रीयप्रक्रियाभिः नाम शास्त्रीयप्रक्रिया यदा सम्पन्ना भवति, परिनिष्ठितानां नाम तत्र प्रकृति प्रत्यय संस्कारविशेषं विधाय तत्र अन्तिमं स्वरूपं पदस्य अस्माकं पुरतः यद् उपस्थितं भवति तत् परिनिष्ठितत्वम् इत्युच्यते। अतः परिनिष्ठितानां रामः कृष्णः, यथा रामः इत्यत्र वर्तते, राम इति अकारान्तात् सुप्रत्ययः आयाति, प्रथमाविभक्तेः एकवचने सस्य ऋत्वे विसर्गे सति रामः इति सिद्ध्यति। एवमेव कृष्णः इति अस्ति, कृष्णशब्दात् सुप्रत्ययः आयाति, अतः तत्र कृष्णः इति पदं सिद्ध्यति। समीचीनं। रामः कृष्णः इत्यादिशब्दानां प्रयोगे क्रियमाणे एव नाम यदा वयम् एतादृशानां शब्दानां मुखेन प्रयोगं कुर्मः, उच्चारणं कुर्मः, व्यवहारं वा कुर्मः, तदा एव प्रयोगे क्रियमाणे एव ह्रस्वस्य अवर्णस्य संवृतत्वम् इत्यर्थः। तर्हि तेषु तत्र प्रयोगेषु यः ह्रस्वः अवर्णः श्रूयमाणः वर्तते, यथा रामः इत्यत्र मकारात् परः अ इति वर्णः श्रूयमाणः वर्तते, एवमेव कृष्णः इत्यत्र णकारात् परः अ इति वर्णः श्रूयमाणः वर्तते, अतः तस्य अवर्णस्य संवृतत्वं भवति इत्यर्थः। नाम यदा मुखेन प्रयोगः क्रियते तदा, व्यवह्रियते यदा तदा। प्रक्रियादशायां तु अग्रे कथयति व्याख्याता किं प्रक्रियेति नाम प्रक्रिया मूले उक्तं प्रक्रियादशायां तु विवृतम् एव। नाम प्रक्रियादशा या वर्तते तस्यां दशायां तु अस्य अवर्णस्य ह्रस्वस्य अवर्णस्यापि विवृतत्वम् एव भवति। नाम प्रक्रिया का अत्र शास्त्रीयप्रक्रिया इति वक्ष्यते अग्रे। नाम यदा अस्माभिः मुखात् उच्चारणं क्रियमाणं वर्तते अथवा प्रयोगः अस्य अवर्णस्य क्वचित् पदेषु क्रियमाणः भवति, तदा एषः अस्य संवृतत्वं भवति। यदा तु शास्त्रीया प्रक्रिया
तत्र व्यवह्रियमाणा भवति अथवा शास्त्रीयप्रक्रिया निष्पाद्यमाना भवति तदा तु अस्य विवृतत्वं भवति इत्युच्यते। तद् कथयति अग्रे। शास्त्रीयकार्यप्रवृत्तिसमये प्रक्रियादशा का? शास्त्रीयकार्यप्रवृत्तिः प्रक्रियादशा भवति। यथा दण्ड आढकम् इत्यत्र दण्ड आढकम् इत्यत्र अकस्सवर्णे दीर्घः इत्यनेन सवर्णदीर्घः वक्तव्यः वर्तते। ततः परं दण्डाढकम् इति प्रयोगः सिद्ध्यति। एवं खलु एषा शास्त्रीयप्रक्रिया वर्तते अथवा एषा शास्त्रीयकार्यप्रवृत्तिः वर्तते। अतः तत् शास्त्रीयकार्यप्रवृत्तिसमये तु कथयन्नस्ति अग्रे ह्रस्वस्य अवर्णस्य ह्रस्वस्यापि अवर्णस्य नाम ह्रस्वः यः अवर्णः तत्र दृश्यते। यथा दण्ड आढकम् इत्यत्र डकारोत्तरवर्ति अकारः वर्तते सः ह्रस्वः अवर्णः तस्य ह्रस्वस्य अवर्णस्यापि विवृतत्वम् अस्त्येव नाम विवृतत्वं भवत्येव इत्यर्थः। एवं किल तर्हि प्रकृते दण्ड आढकम् इत्यत्र शास्त्रीयप्रक्रिया यदा अस्माभिः निर्वोढव्या वर्तते तदा तस्य विवृतत्वं भवति। विवृतत्वे सति तस्मात् परतः यः आढकम् इत्यस्य आकारः वर्तते तस्यापि विवृतत्वम् अस्ति एव। विवृतं स्वराणाम् ऊष्मणां च इति यद्वचनं पूर्वमुक्तम्। अतः तस्यापि विवृतत्वम् अस्ति एव इति कृत्वा अत्र उभयोः द्वयोः अपि मिथः नाम सवर्ण संज्ञा जायते। सवर्णसंज्ञा कुतः? प्रयत्नसाम्यं भवति खलु। प्रयत्नसाम्यं तत्र सावर्ण्ये सत्येव तत्र वयं सवर्णदीर्घस्य अत्र प्रवृत्तिं कर्तुं शक्नुमः। सावर्ण्यं च कदा? यदा उच्चारणस्थानानाम् आभ्यन्तरप्रयत्नानां च एकरूपता समानता भवति। समीचीनम्। उच्चारणस्थानं तु ह्रस्वस्य अवर्णस्यापि कण्ठ एव दीर्घस्यापि आ इत्यस्यापि कण्ठ एव इति अस्माभिः पूर्वं चर्चितम् एव। परन्तु प्रयत्नभेदसंशयः जायमानः आसीत्। तस्य संशयस्य वारणाय अत्र सिद्धान्तः कश्चन उच्यते। भोः शास्त्रीयप्रक्रियायाः यदा निर्वाहः भवति अथवा शास्त्रीयप्रक्रिया अस्माभिः निर्वोढव्या भवति तदा तु ह्रस्वस्य अवर्णः ह्रस्वः अवर्णः अपि विवृतः एव। अतः अयमपि विवृतः सम्पन्नः आढकः इत्यस्य आकारः अपि विवृतः अस्ति एव। अतः सवर्णत्वं लभ्यते। सवर्णत्वात् प्रकृते सवर्णदीर्घः भवति इति। एवं किल। ततः दण्डाढकम् इत्यादयः प्रयोगाः सिद्ध्यन्ति इति कथयति। अग्रे एतमेव विषयम् अत्र अग्रे प्रपञ्चयिष्यति विस्तरेण। तद् अतः मन्दं मन्दम् एकमेकं विषयं बोधयन् गच्छन् अस्ति व्याख्याता। अग्रे कथयति शिक्षावचनसिद्धं स्वाभाविकं ह्रस्वावर्णस्य अवर्णस्य एवं रीत्या अत्र सवर्णदीर्घः अस्ति दीर्घसन्धिः अस्ति। अतः तत्र तद्विभज्य पठन् अस्मि। ह्रस्व अवर्णस्य अर्थात् तत् मेलयित्वा यदि पठामः ह्रस्वावर्णस्य संवृतत्वं प्रच्याव्य शास्त्रमूलभूते वर्णसमाम्नाये तस्य विवृतत्वेन उपदिष्टतया कृत्सनशास्त्रीयप्रक्रियासमये ह्रस्वस्य अपि अवर्णस्य विवृतत्वेन दण्डाढकम् इत्यादौ सवर्णदीर्घकार्यं निर्बाधमिति अय्युणिति सूत्रे भाष्ये स्पष्टं सूत्रभाष्ये स्पष्टं। दीर्घा पङ्क्तिः अस्ति, चिन्ता मास्तु, अहं बोधयामि। एकैकस्यापि पदस्य अत्र अर्थं कुर्वन् गच्छामः सर्वापि पङ्क्तिः अवगता भविष्यति। पश्यन्तु किं कथयति। वस्तुतः मुख्यः विषयः तु अत्र यः उच्यमानः अस्ति सः अस्माभिः अवगतः एव अस्ति। तस्य एव अत्र अग्रे व्याख्यानविस्तारः अस्ति इति चिन्तयन्तु भवन्तः। अस्माभिः एतावता कः विषयः अवगतः अस्ति? एतावता अस्माभिः इदम् अवगतं वर्तते। एषः ह्रस्वः अवर्णः दण्ड आढकम् इत्यादि सवर्णदीर्घ रूपिण्यां शास्त्रीयप्रक्रियायां कृतायाम् अथवा कर्तव्यायां
संवृतः न परन्तु विवृतः भवति। अतः तस्य सोऽपि विवृतः आढकम् इत्यस्य आकारापि विवृतः सवर्णदीर्घः भवति। परन्तु उच्चारणं यदा भवति तद् उच्चारणसमये अथवा प्रयोगसमये तु अस्य संवृतत्वम् एव भवति इति। सा च प्रयोगदशा च न शास्त्रीयदशा अथवा प्रक्रियादशा अथवा शास्त्रीया प्रक्रिया एकः भिन्नः विषयः। तस्य वर्णस्य सामान्येन प्रयोगः मुखेन सः भिन्नः विषयः भवतु। पङ्क्तिं प्रविशामः, पुनः समन्वयनं कुर्मः। किं कथयति? शिक्षावचनसिद्धं स्वाभाविकं ह्रस्वस्य अवर्णस्य संवृतत्वं प्रच्याव्य, नाम ह्रस्वः अवर्णः वर्तते यः, तस्य ह्रस्वस्य अवर्णस्य संवृतत्वं क्व उक्तं, कस्मिन् शास्त्रे उक्तम् इत्येतत् अष्टाध्याय्याम् उक्तं वा? न, अष्टाध्याय्यां न उक्तम्। एते वर्णाः इमे आभ्यन्तरप्रयत्नाः भवन्ति, इमे बाह्यप्रयत्नाः भवन्ति इति विषयः क्व उक्तः इति चेत् शिक्षायाम् उक्तः, पाणिनीयशिक्षायाम् उक्तः, अथवा अन्यासु वर्णशिक्षासु अपि अयं विषयः उक्तः भवति। अतः तद् कथयति शिक्षावचनसिद्धं स्वाभाविकं ह्रस्वावर्णस्य नाम ह्रस्व अवर्णस्य संवृतत्वं प्रच्याव्य, नाम तस्य संवृतत्वं यद् वचनेषु उक्तं तद् प्रच्याव्य अर्थात् अपाकृत्य, प्रच्याव्य इति विशिष्टः प्रयोगः व्याख्यात्रा कृतः वर्तते। तस्य अर्थं बोधयामि। आदौ तु अस्य प्रकृतिं पश्यन्तु, प्रकृतिप्रत्ययविभागं पश्यन्तु। अत्र उपसर्गपूर्वकः च्युसहने, च्यु कः धातुः? च्यु इति धातुः भवति। च्युसहने इति धातुः भवति। चौरादिकः सः धातुः, चुरादिगणस्थः धातुः भवति। चुरादिभ्यः णिच् भवति, स्वार्थिकः णिच् भवति। अतः णिजन्तात् उपसर्गपूर्वक च्यु इति धातोः, कीदृशः धातुः? णिजन्तः धातुः। तस्मात् णिजन्तात् क्तप्रत्ययः भवति। क्तप्रत्ययस्य स्थाने समासेन पूर्वेक्तो लिप् इत्यनेन सूत्रेण ल्यपि सति प्रयोगः भवति प्रच्याव्या इति। तस्य विस्तरेण रूपसिद्धिः तु अस्माभिः अग्रे पठिष्यते। ण्यन्तां व्यवस्थां यदा वयं ज्ञातवन्तः भविष्यामः, ततः कृत्सु समासेन पूर्वेक्तो लिप् इति सूत्रं वयं यदा पठिष्यामः, क्त्वा प्रत्ययमादौ यदा पठिष्यामः, तस्य स्थाने ल्यप् इति आदेशः भवति इति च यदा वयं पठिष्यामः, अपि च तत्र वृद्ध्यादिविषयः सर्वोऽपि स्वार्थिकः णिच्केन भवति इत्यादि सर्वं यदा अस्माभिः अग्रे पठिष्यते, ततः परमेव वयं प्रच्याव्य इत्यस्य प्रयोगस्य विस्तरेण रूपसिद्धिं ज्ञास्यामः। सद्यः अस्य पदस्य ल्यबन्तस्य पदस्य स्थूलपरिचयः भवतु इति कृत्वा विशिष्टः प्रयोगः व्याख्यात्रा कृतः अस्ति इति कृत्वा भवतां परिचयार्थं सामान्येन अत्र प्रकृतिप्रत्ययविभागमात्रं प्रदर्शितं मया भवतु। आं, तर्हि अस्य अर्थः कः? यद्यपि शुद्धस्य धातोस्तु अर्थः च्युसहने इति, परन्तु तत्र उपसर्ग योजनबलात् अथवा उपसर्गयोजनात् तस्य भिन्नः अर्थः भवति। तर्हि प्रकृते अत्र प्रच्याव्य इत्यस्य अर्थः नाम पृथक्कृत्य अथवा अपाकृत्य इति वयं वक्तुं शक्नुमः। समीचीनम्। अतः किं कथयति पश्यन्तु, पुनः आयान्तु। तर्हि प्रच्याव्य अर्थात् अपाकृत्य इति, नाम ततः तम् अपाकृत्य अथवा तस्य संवृतत्वम् अपाकृत्य नाम अपसार्य इति वा अर्थः अस्माभिः अत्र सारल्येन पङ्क्तेः अवगमनाय बुद्धौ स्थापनीयः भवतु। पुनः पङ्क्तौ प्रविशामः। आरम्भात् पुनः शिक्षावचनसिद्धं स्वाभाविकं ह्रस्व अवर्णस्य संवृतत्वं, नाम शिक्षावचने यत् स्वाभाविकतया ह्रस्वस्य अवर्णस्य संवृतत्वं यदुक्तं वर्तते तत् प्रच्याव्य नाम तत् अपाकृत्य किं कथयति? शास्त्रमूलभूते
वर्णसमाम्नाये नाम व्याकरणशास्त्रस्य भूतः यः वर्तते वर्णसमाम्नायः अर्थात् प्रत्याहारसूत्राणि यानि भवन्ति तत्र व्याकरणशास्त्रस्य मूलतया आधाररूपाणि तानि एव सूत्राणि वर्तन्ते एवं खलु। अतः शास्त्रमूलभूते वर्णसमाम्नाये तस्य विवृतत्वेन उपदिष्टतया नाम अय्युण् इत्यत्र अयम् अ इति यः वर्तते सः विवृतत्वेन उपदिष्टः वर्तते। केन? उपदेष्ट्रा। उपदेष्टा कः? पाणिनिः। केषाञ्चन मते, अपरेषां मते तु पाणिनिः न शिवः, ढक्कातः सूत्राणि आगतानि इति। तत्र अहं नाम श्रोतृषु एव तं विषयं त्यजामि, ते एव स्वश्रद्धावशात् अङ्गीकुर्युः इत्येव कथयामि। मम मतं तु पाणिनीयरचितम् एव वर्णसमाम्नाय जालम् अथवा प्रत्याहारसूत्राणि पाणिनीयरचितानि एव इति मया पूर्वं विस्तरेण चर्चितमेव वर्तते, पुनः अत्र वक्तव्यमिति नास्ति। यदि भवन्तः अस्तु ढक्कातः इमानि आगतानि शिवेन दत्तानि इति अङ्गीकुर्वन्ति तत्रापि नास्ति विषयः। अस्माकं विषयः तु अत्र शास्त्रावगमनेन वर्तते। अस्तु, तर्हि वर्णसमाम्नाये तस्य विवृतत्वेन उपदिष्टतया नाम तत्र सूत्रकारेण अथवा यः उपदेष्टा वर्तते प्रत्याहारसूत्राणां तेन तत्र अवर्णः यः वर्तते सः अवर्णः तत्र विवृतत्वेन उपदिष्टः वर्तते। यद्यपि एतेन प्रसङ्गेन अपि ज्ञायते यत् पाणिनिः एव तत्र उपदेष्टा वर्तते। कुतः? यतः शिक्षावचने किम् उक्तवान् पूर्वं नाम शिक्षावचनसिद्धं स्वाभाविकं ह्रस्वस्य अवर्णस्य संवृतत्वं प्रच्याव्य नाम शिक्षावचने अस्य संवृतत्वम् उक्तं। केन उक्तं? पाणिनिना उक्तं। तर्हि पाणिनिना उक्तं यदि तर्हि तस्य संवृतत्वम् अपाकृत्य विवृतत्वस्य पाठः केन कृतः इत्येतत् पाणिनिनैव कृतः खलु, अन्येन केन कृतः? अथवा अत्र वक्तव्यं यत् तत्र शिक्षावचने एवम् उक्तं तर्हि तु एषापि आपत्तिः भवति। नाम शिक्षावचनं पूर्वमुक्तं वर्तते, ततः तस्य पाणिनेः शिक्षावचने उक्तं संवृतम् अकारम् इदानीं शिवः आगत्य ढकातः तस्मै प्रदाय विवृतं करोति। तथा कथं? तत्र तु वदन्ति पाणिनिः तु मूर्खः आसीत्, अज्ञः आसीत्, सः तु आदौ हिमालयं गत्वा तपः कृत्वा ततः परं शिवसूत्राणि स्वीकृत्य ततः व्याकरणं रचितवान्। परन्तु शिक्षाग्रन्थस्य क्रमः आदौ भवति इत्यपि ऐतिह्यं भवति। तदर्थं व्याकरणस्य इतिहासग्रन्थः अपि अवश्यं पठनीयाः भवतु। अस्तु, स्यान्नाम अयं विवादस्य विषयः। वयं पुनरपि प्रकृते एव आगच्छामः। तर्हि वर्णसमाम्नाये तस्य विवृतत्वेन उपदिष्टतया नाम अय्युण् इत्यादीनि यानि प्रत्याहारसूत्राणि वर्तन्ते। नाम वर्णसमाम्नाय समाम्नाय इति व्यवहारः कस्मै? प्रत्याहारसूत्रेभ्यः अयं व्यवहारः इति पूर्वमुक्तमेव अस्ति। तर्हि तत्र नाम अय्युण् इत्यादिषु सूत्रेषु अथवा अय्युण् इत्यादिसूत्रे तस्य विवृतत्वेन उपदिष्टतया नाम विवृतत्वेन अस्य अ इति वर्णस्य उपदेशः कृतः वर्तते। उपदिष्टतया कृत्सनशास्त्रीयप्रक्रियासमये नाम समग्रापि शास्त्रे, कृत्सनं नाम समग्रं, समग्रापि शास्त्रीयप्रक्रिया यदा व्यवह्रियते तत्समये ह्रस्वस्य अवर्णस्य विवृतत्वेन नाम ह्रस्वः यः अवर्णः तस्य विवृतत्वं भवति। कुतः? यतः सः सिद्धान्तः वैयाकरणानां यदा अय्युण् इत्यस्मिन् सूत्रे अ इति विवृतः पठितः वर्तते, विवृतत्वेन तस्य उपदेशः कृतः वर्तते। अतः तम् अवर्णम् एव आदाय यत्र कुत्रापि अग्रे शास्त्रीयप्रक्रियायां नाम वृद्धिरादैचि इत्यतः आरब्धेषु सूत्रेषु यत्र कुत्रापि अ इति श्रूयते शास्त्रीयप्रक्रियानिमित्तं सः अवर्णः विवृतः एव। अतः विवृतत्वेन किं कथयति? दण्डाढकम् इत्यादौ सवर्णदीर्घादिकार्यं निर्बाधम् इति अय्युणसूत्र इति अय्युण् इति सूत्रभाष्ये स्पष्टं। पश्यन्तु, भाष्यकारः एवं कथयति यत् महर्षिः पाणिनिः तत्र शिक्षायां तु संवृतम् उक्तवान् अ इति वर्णं, परन्तु अग्रे आगत्य अय्युण् इत्यत्र प्रत्याहारसूत्रपठनवेलायां तम् अवर्णं
विवृतं कृतवान् कुतः यतः शास्त्रीयप्रक्रियायां तत्र विवृतत्वेन एव अपेक्षा वर्तते ह्रस्वस्य अवर्णस्य तेन दण्ड आढकम् इत्यत्र दण्ड इति ह्रस्वस्य अवर्णस्य आढकम् इति दीर्घस्य आवर्णस्य उभयोः अपि एकः एव आभ्यन्तरप्रयत्नः भवति स च विवृतः आभ्यन्तरप्रयत्नत्वात् उभयोः अपि वर्णसाम्यं भवति क्षन्तव्यः सावर्ण्यं भवति सवर्णसंज्ञा भवति इति कृत्वा तत्र अकः सवर्णे दीर्घः इत्यस्य सूत्रस्य प्रवृत्तिः भवति तत्प्रवृत्त्या तत्र दण्डाढकम् इति सिद्ध्यति इति अस्मिन् अयुण इति सूत्रस्य भाष्यं यद् वर्तते तत्र स्पष्टतया महाभाष्यकारेण पतञ्जलिना ऋषिणा उक्तं वर्तते इति समीचीनं यद्यपि अत्र भवतां मनस्सु शङ्का स्यात् नाम भाष्यकारेण उक्तं तत् सत्यं परन्तु अत्र भाष्येऽपि सिद्धान्तः कुतः आगतः नाम पाणिनेः एव वचनानां खलु व्याख्यानं भाष्यमपि अतः भाष्यसिद्धान्तः कुतः आगतः तद्विषयेपि अचिरेण एव स्पष्टता भविष्यति नाम एतत् सूत्रकारेण स्वयमेव उक्तं वर्तते वैखर्या उक्तं वर्तते किं यत् प्रक्रियादशायाम् एषः अवर्णः विवृतः भवति अन्यथा प्रयोगे तु एषः संवृतः एव भवति इत्यर्थः अस्तु भवतु क्रमेणैव गच्छामः सर्वे विषयाः अग्रे स्पष्टाः भविष्यन्ति अग्रे कथयन् अस्ति एवञ्च ह्रस्वस्य अवर्णस्य संवृतमिति नाम ह्रस्वः यः अवर्णः भवति तस्य संवृतत्वं भवति इति शिक्षावचनं परिशेषात् नाम शिक्षायाम् उक्तं वर्तते इदं पाणिनीयशिक्षायाम् इदम् उक्तं वर्तते शिक्षावचनं परिशेषात् परिनिष्ठितदशायामेव पर्यवस्यति इति न तद् आनर्थक्यम् इति भावः नाम शिक्षायां तर्हि नाम प्रक्रियादशायाम् अस्य अवर्णस्य विवृतत्वं कृतं दण्डाढकम् इत्यादीनां प्रयोगाणां सिद्ध्यर्थं दण्डाढकं तु इति उदाहरणाय एकं स्थलं गृहीतम् एवमेव तत्र प्रक्रियादशाः बह्व्यः वर्तन्ते बहूनि उदाहरणानि सन्ति बहुत्र च प्रयोजनम् अस्ति तद् अग्रे अग्रे स्पष्टीभविष्यति सारल्याय विषयस्य अवगमनाय तत्र एकमेव उदाहरणं सद्यः प्रदत्तम् तर्हि अत्र किञ्चित् एवं चिन्तनीयम् एवं पूर्वपक्षः उत्थापनीयः शिक्षायाम् उक्तस्य अवर्णस्य संवृतभूतस्य विवृतत्वं विधीयते तर्हि शिक्षायां तस्य संवृतत्वं यदुक्तं तस्य किं प्रयोजनं संवृतत्वकथने तस्य प्रयोजनं किं यदा विवृतत्वमेव विधातव्यं वर्तते साक्षात् विवृतविधानमेव क्रियेत शिक्षायां संवृतत्वं कुतः उच्यते आनर्थक्यं तर्हि स्यात् नाम ह्रस्वस्य अवर्णस्य संवृतत्वेन पाठः अनर्थकः स्यात् प्रयोजनमेव नास्ति साक्षात् तस्य विवृतत्वमेव वक्तव्यं शिक्षायामपि इचेत् न तथा अनर्थक्यं नास्ति सार्थक्यमेव अस्ति कथयति सार्थक्यं कथमस्ति तद् अस्यां पङ्क्तौ उक्तं वर्तते किम् एवञ्च ह्रस्वस्य अवर्णस्य संवृतमिति शिक्षावचनं नाम शिक्षायाम् इति यदुक्तं परिशेषात् नाम तत्र परिनिष्ठितदशायां नाम परिशेषात् नाम सः विषयः अस्त्येव विवृतत्वं तु प्रक्रियादशायामेव उक्तं प्रक्रियादशातः परिशेषः कस्याः दशायाः आयातः नाम अवशिष्टा का दशा अप्रक्रियादशा का वर्तते प्रयोगदशा नाम अस्माभिः मुखेन यदा तस्य अवर्णस्य क्वचित् पदेषु प्रयोगः क्रियते तदा इति एवं खलु परिशेषात् परिनिष्ठितदशायामेव परिनिष्ठितदशा नाम तदेव रामः कृष्णः इति सम्पन्नानि नाम प्रक्रिया सर्वामपि प्रक्रियां विधाय या कापि प्रक्रिया भवतु नाम सर्वामपि प्रकृतिप्रत्ययसम्बन्धिनी या प्रक्रिया वर्तते तां प्रक्रियां तस्याः प्रक्रियायाः तत्र सम्पादनात् परं यत् अस्माकं सविधे सिद्धं पदं यल्लब्धं वर्तते
तद्दशायामेव परिनिष्ठितदशायामेव यथा रामः कृष्णः इति पूर्वं चर्चितमेव पर्यवस्यति नाम शिक्षावचनं तत्र तस्य पर्यवसानं तत्र भवति इत्यर्थः। नाम तस्य सार्थक्यम् अथवा चारितार्थ्यं तत्र वर्तते इति कृत्वा न तदा आनर्थक्यम् इति भावः। नाम शिक्षावचनस्यापि आनर्थक्यं मा चिन्तयन्तु इति। अपि च अत्र एकं वचनमिदं एकः विषयः अत्र स्पष्टीकर्तव्यः वर्तते। यदि ह्रस्वस्य अवर्णस्यापि विवृतत्वमेव स्यात् तर्हि ह्रस्वस्य अवर्णस्य यथा श्रवणम् अस्माकं भवति संवृतत्वेन प्रयोगवेलायां तथा न स्यात्, न वा? राम अथवा रामः इति वदामः, रामाः तस्य विवृतत्वमेव वक्तव्यं स्यात्, द्रष्टुमेव सः संवृतः स्यात्, द्रष्टुमेव सः ह्रस्वः स्यात्, परन्तु विवृतत्वेन तस्य उच्चारणं दीर्घवत् कर्तव्यं, विस्तृतम् उच्चारणं कर्तव्यं। विवृतं नाम विस्तृतम् उच्चारणम्, आ इति यथा उच्यते। रामः इति तु कदापि न श्रूयेत, रामाः इत्येव श्रूयेत। एवमेव कृष्णः इति तु कदापि न श्रूयेत, कृष्णाः इत्येव श्रूयेत। तथा चेत् तस्य ह्रस्वस्य अवर्णस्य उच्चारणसमये भ्रान्ताः स्युः जनाः। अतः प्रयोगवेलायाम् एषः ह्रस्वः अवर्णः ह्रस्व एव भवतु, क्षन्तव्यः संवृत एव भवतु इति कृत्वा तत्र शिक्षायाम् उक्तस्य अवर्णस्यापि चारितार्थ्यं वर्तते एव, आनर्थक्यं तस्य नास्ति। तत्र सिद्धान्तः वर्तते, नाम प्रक्रियादशायां तत्र अस्य विवृतत्वम् एव भवति। संवृतः अस्ति चेदपि, ह्रस्वः अस्ति चेदपि अस्य विवृतत्वम् एव भवति। कुतः? सावर्ण्यत्वस्य उपपादनाय, नाम सवर्णसंज्ञा भवतु एतदर्थं। दण्डाढकम् इत्यादयः प्रयोगाः सिद्धाः भवन्तु एतदर्थं च। समीचीनम्। इदानीम् अग्रे किं कथयन्नस्ति व्याख्याता तत् पश्यामः। कथयति, अयञ्च शिक्षावचनसङ्कोचः सूत्रकारस्यापि सम्मतः। नाम एतावता तु भाष्ये एवमेवम् उक्तं। नाम अय्युण् इत्यत्र सूत्रभाष्ये सूत्रकारेण उक्तं शिक्षायाम् अयं संवृतः वर्तते, प्रयोगदशायां तु अयं विवृतः एव भवति, अतः दण्डाढकम् इत्यादयः प्रयोगाः सिद्ध्यन्ति। सत्यं, परन्तु अयं शिक्षावचनसङ्कोचः, नाम शिक्षायां सङ्कोचः कः? नाम शिक्षायां तत्र संवृतः उक्तः, तथापि सः पूर्णतया संवृतः न भवति, प्रक्रियादशायां सः विवृतः भवति इति यः सङ्कोचः शिक्षावचने उक्तस्य संवृतस्य अवर्णस्य कृतः वर्तते। सङ्कोचः नाम कः? नाम सः पूर्णतया संवृतः, सर्वथा संवृतः नास्ति इत्येव सः सङ्कोचः वस्तुतः। नाम तस्य धर्मस्य तस्मिन् विद्यमानस्य कश्चन गुणविशेषस्य सङ्कोचः अयं। नाम पूर्णतया संवृतः नास्ति भवान् क्वचित् विवृतः अपि वर्तते, अकारः, ह्रस्वः अकारः। अतः प्रक्रियादशायामेव भवान् विवृतः, प्रयोगदशायां तु भवान् संवृतः इति यदुक्तं तच्च एतादृशः यः सङ्कोचः कृतः सः सूत्रकारस्यापि सम्मतः। नाम सूत्रकारेण अपि इदं ध्वनितं वर्तते, ज्ञापितं वर्तते, साक्षात् उक्तं वर्तते इति कथयति। इत्यत आह, नाम सूत्रकारस्यापि इदं कथं सम्मतं भवति इति तदर्थं कथयति। किम् आह इति चेत् तत् पश्यन्तु। एतच्चेति अर्थात् मूले द्रष्टव्यम् इत्यर्थः। एतच्च सूत्रकारेण ज्ञापितं, नाम अयं विषयः सूत्रकारेण स्वतः अस्माकं कृते ज्ञापितो वर्तते इत्यर्थः। एवं खलु? एतदेव उपपादयितुं प्रतिजानीते, नाम अस्य एव प्रतिपादनाय अथवा उपपादनं नाम तस्य सिद्ध्यर्थं, नाम यः विषयः एतावता अस्माभिः चर्चितः, कः? ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं, प्रक्रियादशायां तु विवृतमेव इति योऽयं विषयः अस्माभिः एतावता चर्चितः, तस्यैव उपपादनाय नाम सिद्ध्यर्थं प्रतिजानीते, नाम अभ्युपगच्छति इत्यर्थः। अथवा
एवं रीत्या मया अग्रे प्रतिपादनं कर्तव्यं वर्तते इति सः प्रतिज्ञा इत्यस्य कः अर्थः? प्रतिज्ञानुनासिक्याः पाणिनीयः इत्यत्र पठितमासीत् खलु, प्रतिज्ञायते अभ्युपगम्यते इति प्रतिज्ञा। अतः प्रति उपसर्गपूर्वक ज्ञाधातुः तत्र भवति, स एव धातुः अत्रापि अस्ति, प्रतिजानीते प्रति उपसर्गपूर्वक ज्ञाधातुः इति। नाम अभ्युपगच्छति, नाम एवं रीत्या अवगत्य अग्रे प्रस्तौति, कथयति, प्रसङ्गानुसारं सूत्रस्य अत्र आनयनं कृत्वा विषयस्य प्रतिपादनं करोति इत्यर्थः। समीचीनम्। तर्हि कथयति तथा हीति, मूले पश्यन्तु, तथा हीति, तथा हि इति मूले उक्तं। कथयति अग्रे व्याख्याता, यथा एतद् ज्ञापितं भवति तथा स्पष्टम् उपपाद्यते इत्यर्थः। नाम यथा एतद् ज्ञापितं भवति, किं ज्ञापितं भवति? नाम ह्रस्वस्य अवर्णस्य प्रयोगे संवृतं भवति, संवृतं प्रयत्नं भवति, प्रक्रियादशायां तु विवृतम् एव भवति इति एतद् सर्वम् अपि यथा ज्ञापितं भवति तथा स्पष्टम् उपपाद्यते, अर्थात् तथा स्पष्टतया अत्र उपपाद्यते। उपपाद्यते नाम साध्यते इति। तत् कथं? तदग्रे उच्यते। सूत्रमस्ति इति। सूत्रस्य पदच्छेदं पश्यामः। द्विपदात्मकम् इदं सूत्रं भवति। सर्वं पदच्छेदादिकम् अस्माकं कृते व्याख्याता एव कथयिष्यति, अतः यथा व्याख्यं गच्छामः अग्रे। किं कथयति? व्याकरणशास्त्रस्य अन्तिमम् इदं सूत्रं द्विपदं। नाम अस्माकं व्याकरणशास्त्रस्य अष्टाध्यायी इति यः अयं मुख्यः ग्रन्थः, तस्य ग्रन्थस्य अन्तिमं सूत्रं भवति। अष्टौ अध्यायाः अष्टाध्यायी इति ग्रन्थे वर्तन्ते। तत्र च प्रत्यध्यायं 4 पादाः वर्तन्ते। तत्र अष्टमाध्यायस्य 4 पादस्य तत्र अन्तिमम् इदं सूत्रं भवति इति। अष्टाध्यायस्य 4पादस्य अष्टषष्टम् अथवा अष्टषष्टितमं सूत्रम् इदं भवति। 68 अन्तिमम्। अस्तु, कथयति द्विपदं, द्वे पदे यस्य तत् द्विपदं बहुव्रीहिः। अस्तु, द्विपदात्मकम् इदं सूत्रं कथयति अग्रे। तत्र इति प्रथमं पदं विवृतपरं लुप्तषष्ठीकम्। तत्र प्रथमं पदं यद् वर्तते इति, तत्र विभक्तिः का वर्तते? षष्ठी विभक्तिः वर्तते, परन्तु न श्रूयते। कुतः न श्रूयते तस्मिन् विषये मया अत्र किञ्चित् वक्तव्यं वर्तते, परन्तु अस्याः पङ्क्तेः एकवारम् अर्थं सर्वं समापयामः। किं कथयन्नस्ति व्याख्याता अत्र? नाम इति सूत्रे प्रथमं तत्र इति यद् वर्तते तत् पदमेव वर्तते। प्रथमम् इति पदं विवृतपरं, नाम तस्य अर्थस्य तस्य इत्यस्य अर्थः तत्र विवृतः इति वर्तते। नाम विवृतं बोधयति सः प्रथमं इति वर्णः, अथवा अत्र विद्यमानम् अस्मिन् सूत्रे विद्यमानं प्रथमम् इति पदं विवृतं बोधे, नाम विवृतपरं वर्तते, नाम विवृतेन सम्बद्धं वर्तते इति। नाम विवृतस्य विषये कथयति। कथं कथयति तु अग्रे इतोपि स्पष्टी भविष्यति। नाम अत्र षष्ठीविभक्तेः एकवचनं वर्तते इति। अग्रे कथयति द्वितीयं तु, द्वितीयः इति यः दृश्यते तत्र वर्णविशेषः, यद्यपि तत् पदम् इत्येव, द्वितीयं तु अर्थात् द्वितीयं पदं तु संवृतपरं लुप्तप्रथमाकं, नाम द्वितीयम् इति अस्ति, तत्र प्रथमा विभक्तिः अस्ति। प्रथमाविभक्तित्वात् तत्र नाम तत्र प्रथमा एव विभक्तिः वर्तते इति कृत्वा, परन्तु सः प्रथमान्तं तत्पदम् इति
किं परं वर्तते, संवृतपरं वर्तते, नाम संवृतेन सम्बद्धं वर्तते, अथवा संवृतं बोधयति सः अ इति वर्णः। अस्तु, अथवा संवृतः एव अस्ति इत्येव अवगच्छन्तु। पूर्वम् अ इति प्राक्तनं यत् षष्ठ्यन्तं पदमुक्तं तद् विवृतः, सः विवृतः इत्येव भवन्तः अवगच्छन्तु। अस्तु, इति द्वयोः पङ्क्त्योः अर्थः। अत्र मया कश्चन विशेषः भवतां कृते वक्तव्यः वर्तते। भवन्तः चिन्तयन्ति अ इति षष्ठीविभक्तिः कथं भोः? एवं चिन्तयेयुः, अ इति प्रथमाविभक्तिः कथं भोः इति चेत्, यद्यपि लोके अ इति षष्ठीविभक्तिः न सुतरां श्रूयते, न च वेदे अपि अ इति षष्ठी वा अथवा प्रथमा क्षन्तव्यः, न च प्रथमा अपि वेदे अपि इति न वक्तव्यमासीत्, न च प्रथमा अपि अथवा प्रथमान्तं पदमपि लोके अ इति न श्रूयते। कदापि प्रथमाविभक्तेः एकवचने किं पदं भवति इति चेत् रामः इति एव शृणुमः खलु। राम इति तु न शृणुमः खलु, राम इति तु मूलशब्दः भवति। एवमेव षष्ठीविभक्तेः एकवचने रामस्य इत्येव खलु शृणुमः, राम इति तु न शृणुमः खलु। तर्हि कथमत्र उच्यते षष्ठीविभक्तिः अस्ति अ इत्यत्र, अपि च द्वितीये द्वितीये अ इति पदे तत्र प्रथमा विभक्तिः वर्तते। यदि षष्ठी प्रथमा च अनयोः उभयोः पदयोः स्यात् तर्हि सूत्रम् अस्य अह इति खलु वक्तव्यम्। तर्हि अस्य अह इति कुतः नोक्तम्? आ इति कुतः उच्यमानं वर्तते सूत्रमिदम् इति चेत्, तत्र इदानीं भवद्भिः किञ्चित् ज्ञातव्यः विषयः अस्ति, श्रोतव्यश्च अस्ति। कदाचित् किञ्चिदिव अयं विषयः पूर्वं चर्चितः अस्ति, विस्तरेण तु न चर्चितः वर्तते, किञ्चित् अधुना चर्च्यते, नाम ईषद् विस्तरेण अधुना चर्च्यते, समग्रविस्तरेण तु अग्रे चर्चयिष्यते। तत्र कश्चन सिद्धान्तः। कः सिद्धान्तः? वैयाकरणानां छन्दोवत् सूत्राणि भवन्ति। अस्माकं वेदाङ्गानि यानि वर्तन्ते तानि वेदाङ्गानि प्रायशः सूत्रक्रमेण गुम्फितानि वर्तन्ते अथवा ग्रथितानि वर्तन्ते तत्तद् वेदाङ्गप्रणेत्रा ऋषिणा प्रायशः कल्पसूत्राणि वा भवन्तु, शिक्षासूत्राणि वा भवन्तु, तत्र ज्योतिषे अपि सूत्रपराः ग्रन्थाः वर्तन्ते, श्लोकपराः अपि वर्तन्ते, सूत्रपराः अपि वर्तन्ते। व्याकरणे तु सर्वमपि सूत्रजातमेव वर्तते, सूत्राणि एव वर्तन्ते। एवमेव वेदाङ्गेषु सूत्रव्यवहारः कश्चन दृश्यते, पर्याप्तः। व्याकरणे तु तावत् सूत्राणि एव वर्तन्ते, यतः प्रवर्तकः अत्र मुख्यतया तत्र प्राणिनिः भवति। ततः प्राक्तनाः ये वैयाकरणाः, व्याकरणस्य रचयितारः, तैरपि सूत्रशैल्या स्वग्रन्थाः उक्ताः वर्तन्ते। अतः एतेषां वेदाङ्गत्वं भवति, व्याकरणस्य वेदाङ्गत्वं प्रसिद्धं वर्तते एव, व्याकरणं मुखं स्मृतम् इति वचनेन। अतः छन्दोवत् सूत्राणि भवन्ति, छन्दो नाम वेदः, वेदवत् सूत्राणि भवन्ति इति कश्चन सिद्धान्तः। परन्तु इत्यपि स्मर्तव्यं, वेदवत् भवन्ति, वेद एव भवन्ति इति नास्ति। यतः वेदस्तु तत्र ऋग्यजुस्सामअथर्वनाम्ना व्यवह्रियते, यस्य च अपौरुषेयत्वं वर्तते। यस्य च पौरुषेयत्वं वर्तते तस्य साक्षात् वेदत्वं न वर्तते, वेदाङ्गत्वं तस्य अस्माभिः वक्तव्यं भवति, अथवा वेदसम्बन्धत्वं तस्य वा वक्तव्यं भवति। अस्तु, अत्रापि भिन्ना भिन्ना दृष्टिः विद्वत्सु वर्तते। केचन यथा अन्ये ब्राह्मणग्रन्थाः वर्तन्ते, आरण्यकग्रन्थाः वर्तन्ते, इत्यादीन् ग्रन्थान् साक्षात् वेदमेव चिन्तयन्ति, वदन्ति च, परन्तु बहवः च तत्र विप्रतिपद्यन्ते। वेद नाम चत्वारः एव वेदाः तत्र वेदशब्देन गृह्यन्ते, अन्ये तु तस्य व्याख्यानपराः ग्रन्थाः वर्तन्ते इत्येव कथयन्ति। भवतु,
सोऽपि एकः विषयः कदाचित् आगते उचिते प्रसङ्गे चर्चयिष्यते। तत्र बहवः प्रसङ्गाः एतादृशाः अग्रे व्याकरणे आगमिष्यन्ति अस्माकं स्वाध्यायक्रमे, तत्र चर्चां करिष्यामः। भवतु। सद्यः इमानि व्याकरणसूत्राणि यानि भवन्ति तानि वेदाङ्गत्वं भजन्ते इति कृत्वा, छन्दोवत् सूत्राणि भवन्ति इति कृत्वा, वेदवत् इमानि भवन्ति इति कृत्वा, वेदे या व्यवस्था भवति शब्दगतव्यवस्था, सा व्यवस्था सूत्रकारेण स्वकीयेषु सूत्रेषु अपि आचर्यते। एवं किल। वेदे कीदृश्याः व्यवस्था, वेदे बह्व्यः व्यवस्थाः भवन्ति, ताः सर्वाः अपि व्यवस्थाः अस्माभिः विस्तरेण अग्रे पठिष्यन्ते। यद्यपि अस्माभिः अधुनापि पठ्यमानं वर्तते, क्वचित् वेदेन सम्बन्धः एतेषामपि वर्तत एव। अस्तु। एवं तर्हि वेदे विभक्तेः लुग् व्यवस्था भवति, विभक्तेः लुक् भवति। एवं किल। यथा गणानां त्वा गणपतिं हवामहे, प्रियाणां त्वा प्रियपतिं हवामहे, एवं रीत्या वेदमन्त्राः श्रूयन्ते किल। तत्र गणानां त्वा इति श्रूयते। त्वा इति को नाम त्वा इत्यनेन किम् अवगम्यते इति चेत् तत्र विभक्तेः लुक् जायते। तत्र गणानां त्वा गणपतिं हवामहे, तत्र त्वाम् इति अस्ति वस्तुतः युष्मच्छब्दस्य द्वितीयाविभक्तेः एकवचनत्वं, परन्तु तत्र विभक्तिः या वर्तते सा न श्रूयते, तस्याः लुक् भवति। तदर्थं पाणिनिना स्वयमेव तत्र वैदिकव्यवस्था उक्ता वर्तते। एकं सूत्रं वर्तते, सुपां सुलुक् पूर्वसवर्णाच्छेया डाड्या या जालः। एवं खलु। सुपां स्थाने एते आदेशाः वेदे भवन्ति। के आदेशाः? सुपां स्थाने के आदेशाः? सुलुक् पूर्वसवर्णाच्छेया डाड्या या जालः। एते केचन आदेशाः अत्र परिगणिताः वर्तन्ते। ते आदेशाः तु विस्तरेण अस्माभिः एतत् सूत्रपठनसमये ज्ञास्यन्ते। सद्यः तेषु एकम् आदेशम् अत्र चिन्तयामि। सुपां सुलुक् नाम सुपां ये सुपः यः विहितः भवति सुप् नाम सुपां स्थाने क्रमशः सु लुक् एतादृशाः आदेशाः भवन्ति। तर्हि अत्र नाम यथा गणानां त्वा इत्यत्र इति सुप् भवति। सुप् नाम सु औजस् इत्यतः आरभ्य ङि औ सुप् एतावत् पर्यन्ताः 21 प्रत्ययाः, तेषु सुप् इत्यपि भवति। अतः क्षन्तव्यः, तेषु इत्यपि भवति। अतः तस्य इत्यस्य लुक् भवति वेदे। अतः तत्र त्वा इति श्रूयते। तादृशी एव व्यवस्था सूत्रकारेणापि स्वीयेषु सूत्रेषु आचर्यते। कुतः? छन्दोवत् सूत्राणि भवन्ति इति न्यायस्य प्रसिद्ध्या अथवा पाणिनेः अथवा ऋषीणां तादृशं व्यवहारं दृष्ट्वा एव अयं निर्णयः अस्माभिः क्रियते। छन्दोवत् सूत्राणि भवन्ति, वेदवत् भवन्ति। अतः वेदे यथा शब्दगता व्यवस्था, सा व्यवस्था तत्र सूत्रेषु अपि व्यवह्रियते सूत्रकारैः। अतः प्रकृतेपि तद्वदेव। इति मूलशब्दः वर्तते, ततः षष्ठी विभक्तिः आनीता सूत्रकारेण। सा षष्ठीविभक्तिः का भवति? एकवचनं। षष्ठीविभक्तेः एकवचनं किम् इति चेत् ङस् इति भवति। अतः ङस् इति यः प्रत्ययः अथवा या विभक्तिः, तस्याः विभक्तेः सुपां सुलुक् पूर्वसवर्णात् छेया डाड्या या जालः इत्यनेन सूत्रेण लुक् भवति। लुक् नाम लोपः भवति। अतः विभक्तिः न श्रूयते। अतः इति तथैव तत्र तिष्ठति। एवमेव अपरम् इति यत् पदं वर्तते अस्मिन् सूत्रे, तस्मादपि अत्र सु इति प्रत्ययः क्रियते। तस्य सु इत्यपि विभक्तिः एव वर्तते। प्रथमविभक्तेः एकवचनस्थः सः प्रत्ययः। अतः तस्याः सु इत्यस्याः विभक्तेः अपि सुपां सुलुक् इत्यनेन सूत्रेण लुक् भवति। अर्थात् सुपां सुलुक् पूर्वसवर्णात् छेया डाड्या या जालः इत्यनेन सूत्रेण लुक् भवति। सति लुकि तत्र किम् अवशिष्यते इति चेत् इत्येव अवशिष्यते। एवं खलु। तर्हि अस्माभिः कथं ज्ञातव्यं? भवतां मनसि एषा अपि शङ्का जायेत। कथं ज्ञातव्यं यत् अत्र एषा विभक्तिः लुप्ता, अस्याः विभक्तेः लोपानन्तरं तत्र
इदम् अस्माभिः कथं ज्ञायेत यद् अत्र एषा विभक्तिः आसीत् अतः एषा विभक्तिः अस्मिन् कारके भवति अतः अस्मात् पदात् लुप्तविभक्तिकात् पदात् अयमर्थः अस्माभिः ग्राह्यः इति कथं ज्ञायेत इति चेत् तदर्थं तत्र प्रसङ्गः द्रष्टव्यः भवति। प्रसङ्गानुसारं क्वचित् ज्ञातं भवति, क्वचित् वेदादिषु तु तत्र यथा प्रसङ्गः प्रवर्तते मन्त्रस्य अन्वयसामर्थ्यात् कदाचित् तादृशः अर्थः कर्तव्यः भवति, तादृशः अर्थः ज्ञातव्यः भवति। अपि च कदाचित् सूक्ते कः विषयः जायमानः कः विषयः तत्र चर्च्यमानः वर्तते वेदे, तं विषयम् आदाय कदाचित् तत्र तदेव नाम तत्र विशेषेण अध्याहारेण कदाचित् अर्थपूर्तिः कर्तव्या भवति। अध्याहारश्च प्रसङ्गानुरोधतया एव भवति। अपि च विविधाः युक्तयः तत्र वेदे तत्र विभक्तेः लुकि सति अर्थग्रहणस्य भवन्ति। तदर्थं यथा क्रमशः वयं पाणिनीयां व्यवस्थाम् अग्रे अग्रे पठिष्यामः, अग्रे अग्रे सः विषयः स्पष्टः स्वतः एव भविष्यति भवतां। किञ्च तदर्थं वैदिकव्याकरणव्यवस्था अपि किञ्चित् अस्माभिः प्राचाख्यादीन् ग्रन्थान् दृष्ट्वा ज्ञातव्या भवति। अस्तु, एवञ्च प्रकृते अपि प्रसङ्गानुरोधेन एव तत्र समग्रापि अष्टाध्यायी पठिता वर्तते। अन्ते इति वचनस्य कः अभिप्रायः, नाम इति अस्य कः अभिप्रायः, नाम तर्हि तत्र अभिप्रायः अयमेव गृह्यते। एकः इति संवृतः यः पठितः आसीत्, नाम यस्य विवृतत्वं कृतं वर्तते अत्र शास्त्रीयदशायां, तस्य विवृतस्य संवृतत्वविधानम् अत्र विवक्षितं वर्तते सूत्रकारस्य इति तत्र सन्दर्भानुसारम् अपेक्षानुसारं व्याख्यानानुसारम् अपि च वृद्धस्य उपदेशानुसारं च अस्माभिः तद् ज्ञातव्यं भवति। अस्माकं पुरतः वृद्धः भवति, वृद्धो नाम ज्ञानवृद्धो भवति महाभाष्यकारः, यं पठित्वैव वयं तत्र एतादृशान् निर्णयान् स्वीकुर्मः। अपि च आचार्यस्य व्यवहारं दृष्ट्वा तत्सर्वं ज्ञायते। आचार्येण दण्डाढकम् इत्यत्र सवर्णदीर्घः कर्तव्यः वर्तते। सः स्वयमेव उक्तवान् अस्ति, किं तुल्यास्य प्रयतनं सवर्णम् इति। अतः दण्डाढकम् इत्यत्र यदि विवृतत्वं न स्यात् तस्य ह्रस्वस्य अवर्णस्य, तर्हि कथं सवर्णदीर्घः स्यात्, कथं दण्डाढकम् इति प्रयोगः सिद्ध्येत्। अतः एतादृशव्यवहारं सर्वमपि आलोच्य सर्वमपि पर्यालोड्य एव अस्माभिः तत्र निर्णयः क्रियते। इत्यस्मिन् सूत्रे सूत्रकारस्य इदमेव विवक्षितं वर्तते यत् अस्य नाम विवृतस्य अकारस्य स्थाने संवृतः अकारः भवति इति एव तस्य विवक्षितं वर्तते। अतः एतादृशी अयं विशेषः अत्र किञ्चित् कुतः उक्तः, ईषत् कुतः उक्तः चेत् एषा विभक्तिलोपव्यवस्था अत्रैव न बहुत्र अग्रे आगमिष्यति। भवन्तः यदि शक्नुवन्ति तर्हि रिक्ते काले यदि भवतां हस्ते अष्टाध्यायी अस्ति तर्हि सुपां सुलुपूर्वसवर्णाच्छया डाड्याजालः इति सूत्रं पठन्तु, तस्य उदाहरणानि पश्यन्तु। तत्र किमपि अवगम्यते वा न वा इति सः भिन्नः विषयः, एकवारं पश्यन्तु रिक्ते काले, तावदेव। यतः एषा विभक्तेः लुक् व्यवस्था अस्माभिः अग्रे बहुषु सूत्रेषु पठनीया अस्ति। अतः तस्य अत्रैव भवतां परिचयः दृढः बुद्धौ तिष्ठेत्, येन अग्रे क्लेशो न स्यात्। तदर्थम् अत्र विशेषेण मया किञ्चित् उक्तं भवतु नाम। तर्हि किम् उक्तवान् व्याख्याता एतावता, तत्र अ इति प्रथमं पदं विवृतपरं लुप्तषष्ठीकं द्वितीयं तु संवृतपरं लुप्तप्रथमाकम् इति। अग्रे किं कथयन् अस्ति तत् पश्यन्तु। ततश्च शिक्षावचनसिद्धं स्वाभाविकं संवृतत्वं प्रच्याव्य, पुनः आगतं तदेव पदं, यस्य च अर्थः अस्माभिः कः कृतः, अपाकृत्य वर्णसमाम्नाये विवृतत्वेन उपदिष्टस्य अवर्णस्य संवृतः अवर्णो भवति इत्यर्थः। नाम सूत्रस्य अर्थं सरलतया अस्माकं कृते बोधयन् अस्ति व्याख्याता। नाम इत्यस्य कः अर्थः इति अर्थात् कथयति। पुनः पङ्क्तौ प्रविशन्तु।
शिक्षावचनं स्वाभाविकं संवृतत्वं प्रत्याव्य नाम स्वभावतया तत्र शिक्षायां यत् ह्रस्वस्य आवरणस्य संवृतत्वम् उक्तं तत् प्रत्याव्य नाम तत् अपाकृत्य वर्णसमाम्नाये नाम प्रत्याहारसूत्रेषु विवृतत्वेन उपदिष्टस्य आवरणस्य संवृतः नाम विवृतत्वेन यस्य उपदेशः कृतः वर्तते क्व तत्र प्रत्याहारसूत्रेषु अय्युण इत्यत्र अ इति विवृतः वर्तते ततः एव सः सर्वत्र अष्टाध्याय्यां प्रसरति कुतः प्रत्याहारेषु प्रविशति स एव अवर्णः अय्युण इत्यत्र पठितः एव अवर्णः प्रत्याहारेषु प्रविशति प्रत्याहारेभ्यः सूत्रेषु प्रविशति सूत्रेभ्यः प्रक्रियाक्रमः अग्रे आरब्धः भवति अतः अय्युण इत्यत्र विद्यमानः एव अवर्णः सर्वत्र वर्तते इत्यर्थः एवं खलु किमुच्यते वर्णसमाम्नाये विवृतत्वेन उपदिष्टस्य वर्णसमाम्नाये नाम प्रत्याहारसूत्रेषु विवृतत्वेन उपदिष्टस्य अवर्णस्य संवृतः अवर्णः भवति इत्यर्थः नाम तस्य नाम विवृतत्वेन उपदिष्टः यः अवर्णः प्रत्याहारसूत्रे यः च अवर्णः शिक्षायां कीदृशः आसीत् संवृतः आसीत् अतः तस्य प्रत्यवः कृतः नाम तस्य संवृतत्वं तत्रैव भवतु ततः प्रत्यवं कृत्वा नाम तस्य तत्रैव संवृतात् संवृतस्य तत्रैव अवरोधं कृत्वा अय्युण इति सूत्रादारभ्य तु अवर्णस्य तत्र विवृतत्वं कृतम् अतः विवृतत्वं कृत्वा वर्णसामाम्नाये विवृतोपदिष्टस्य अवर्णस्य नाम वर्णसामाम्नाये नाम प्रत्याहारेषु विवृतत्वेन यः आवरणः पठितः यस्य च सर्वत्र प्रक्रियादशायां संक्रमणं भवति सः आवरणः तस्य आवरणस्य विवृतस्य संवृतः अवर्णो भवति इत्यर्थः नाम तस्य पुनः अत्र आगत्य संवृतत्वं विधीयते इति नाम तर्हि क्रमः कः एतावता किम् अवगतम् अस्माभिः सारः कः इति चेत् शिक्षायां पाणिनिशिक्षायां ह्रस्वः अवर्णः संवृतः परन्तु अय्युण इत्यतः आरभ्य अथवा अय्युण इत्यस्मिन् सूत्रे तस्य विवृतत्वं कुतः प्रक्रियादशायाः साधनाय प्रक्रियायाः साधनाय दण्डाढकम् इत्यादि साधनाय परन्तु तथा यदि कुर्मः तर्हि तु संवृतत्वस्य बाधः एव स्यात् खलु संवृतत्वं प्रत्याव्य विवृतत्वं विहितम् इति खलु कथयति नाम संवृतत्वम् अपाकृत्य संवृतत्वं नापेक्षितं प्रक्रियादशायां विवृतत्वमेव अपेक्षितं तथा चेत् संवृतत्वस्य अपाकरणम् एव यदि कृतं तर्हि तु तस्य अस्तित्वमेव न स्थितं तर्हि संवृतः इदानीं नावशिष्ट एव तर्हि तस्य विवृतत्वम् अस्ति इति चेत् विवृतत्वम् अस्य नाम प्रक्रियादशायाम् अय्युण इत्यतः आरभ्य अग्रे अष्टाध्याय्याः सूत्रेषु इत्यतः प्राक्तनेषु सूत्रेषु सर्वत्र इत्यस्य विवृतत्वं प्रक्रियासाधनाय इति यदुक्तं तस्य विवृतस्य पुनः इदानीं सर्वान्ते आगत्य संवृतत्वं विधीयते किमर्थं संवृतत्वम् इत्यनेन विधीयमानं वर्तते यतः प्रयोगे सः अवर्णः रक्षितः भवतु संवृतत्वेन एव रक्षितः भवतु अन्यथा संवृतत्वेन ह्रस्वस्य आवरणस्य कदापि श्रवणमेव न स्यात् अतः प्रक्रियादशायाः अपि एतेन मर्यादा जायते अपि च प्रयोगे तस्य आवरणस्य संवृतत्वम् अपि रक्षितं भवति इति तदाह किम् आह विवृतम् अनूद्य इति विधीयते इति मूले द्रष्टव्यम् इत्यर्थः मूले किं कथयति पश्यन्तु विवृतम् अनूद्य संवृतः अनेन विधीयते इति अनूद्य अर्थात् निरूप्य अनूद्य इत्यस्य कः अर्थः निरूप्य नाम विवृतस्य निरूपणं कृत्वा विवृतस्य निरूपणं सूत्रकारेण कुत्र कृतं क्व कृतं वर्तते इति चेत् तदेव अय्युण इत्यत्र अवर्णः यः वर्तते सः विवृतः एव सः विवृतः अस्ति इत्यत्र किं विनिगमकं किं ज्ञापकम् इति चेत् इदमेव एतदेव सूत्रं किम् इति एतत् पठित्वैव ज्ञास्यते अस्माभिः यद् अय्युण इत्यत्र इति विवृतः वर्तते किञ्च महाभाष्यकारेण अपि स्पष्टतया तत्र उक्तं वर्तते यत्
अय्युण् इत्यत्र अकारस्य विवृतोपदेशः वर्तते, नाम विवृतत्वेन उपदेशः सूत्रकारस्य अभीष्टः वर्तते। शिक्षायां यद्यपि अयम् अवर्णः संवृतः, परन्तु अत्र विवृतः वर्तते। अत एव तस्य तेन ये गृहीताः भवन्ति 18 भेदाः, तेऽपि सर्वेपि अत्र प्रक्रियादशायां विवृताः एव भवन्ति इति। यदि स एव संवृतः स्वयं स्यात् तर्हि तस्य अन्ये भेदाः अपि संवृताः एव स्युः, परन्तु तथा न, सः स्वयं विवृतः वर्तते, अतः तस्य सवर्णिनः अपि विवृताः एव वर्तन्ते, दीर्घाः वा प्लुताः वा ये केऽपि वा। समीचीनं। तर्हि मूले किमुक्तं? विवृतम् अनूद्य संवृतः अनेन विधीयते, नाम विवृतं निरूप्य। एतावता कुतः? अय्युण् इत्यतः आरभ्य इत्यतः पूर्वम् अस्य प्रक्रियादशानिमित्तम् अथवा प्रक्रियार्थं विवृतत्वं निरूप्य संवृतः अनेन व्यवह्रियते। केन? इति सूत्रेण। तर्हि इत्यत्र कथं पदविभागः? नाम का विभक्तिः? नाम अस्य अः इति। नाम अस्य नाम अकारस्य, कीदृशस्य अकारस्य? विवृतस्य अकारस्य। कीदृशः अकारः विधीयते इति संवृतः अकारः एतेन सूत्रेण विधीयते इत्यर्थः। समीचीनम्। अग्रे व्याख्याता किं कथयन्नस्ति तत् पश्यामः। अस्तु, प्रतिप्रसूयते इत्यर्थः। नाम सः उत्पन्नः भवति। कः? संवृतः पुनः उत्पन्नः भवति, तस्य पुनः प्रतिप्रसवः भवति इत्यर्थः। समाप्तस्य कस्यचित् पुनः उत्पत्तिः प्रतिप्रसवः इत्युच्यते। अतः सः पुनः संवृतः उत्पन्नः भवति इति कश्चन विषयः अस्माभिः अद्य अत्र पठितः। इतः अग्रे अस्य सूत्रार्थमादाय इतोपि अग्रे, नाम इत्यत्र तु एतस्य तु विषयः समाप्तः एव वर्तते। इदम् अस्य सूत्रस्य अर्थस्तु ज्ञातः एव वर्तते, परन्तु अग्रे अत्र इतोपि अस्ति एतत् सम्बद्धः विचारः अत्र भविष्यति। अतः एतावन्तं विचारं भवन्तः दृढतया बुद्धौ स्थापयन्तु। अग्रिमं विचारं वयम् अग्रिमे पाठे पठिष्यामः। एवञ्च संज्ञाप्रकरणस्य 21तमः पाठः समाप्तिं गच्छति। मङ्गलं। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।